माक्षवियल्ला स्थिरैरङ्गैस्तुष्टुवागुं ससनु विरजे मयि देवैतञ्जलायुः शतमिन्नु शरदो अन्तिदेवाचक्रालचक्राचरसन्तनूनां पुत्रासो चत्र पितरो भवन्ति मानो मर्यारीरिकतायुर्गन्तो अदितिर्जौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः पृथिवे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जन्मं मध्यो शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु षण्णः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भवतु।